శ్రీమన్నారాయణేము నలభై నాలుగో దశకము శ్రీకృష్ణుని జాతకర్మాది సంస్కారము గూఢం తే गूढम् वसुदेव गिरा कर्तुं ते निष्क्रियस्य संस्कारान् निष्क्रियस्य संस्कारान् हृद्गत होरातत्वो गर्गमुनि हृद्गततोरातत्वो गर्गमुनि हृद्गत होरातत्त्वो हृद्गतहोरातत्वो गर्गमुनिस्त्वद्गृहम् विभो गतवान् गर्गमुनिस्त्वद्गृहम् विभो गतवान् गूढम् वसुरे बहिराकर्तुम् ते निष्क्रियस्य संस्कारान् हृद्गतहोरातत्वो गर्गमुनि स्वगृहम् विभो गतवान् नन्दोधनन्दितात्मा वृन्दिष्ठम् नन्दोधनन्दितात्मा वृन्दिष्टम् मानयन्नमुम् यमिनाम् मानयन्नमुम् यमिनाम् मन्दस्मितार्द्रमोचे संस्कारान् मन्दस्मितार्द्रमुचेत् त्वत्संस्कारान् विधातुमुत्सुकधीः दातुमुत्सुकथी नन्दोधनन्दितात्मा वृन्दिष्टम् यमिनाम् मन्दस्मितार्द्रमुचे त्वत्संस्कारान् विधातुमुत्सुकधीः यदुवंसाचार्यत्वात् यदुवंसाचार्यत्वात् सुनिभृतमिद मार्य कार्यमिति कथयन् सुनिभृतमिद मार्य कार्यमिति कथयन् गर्गो निर्गत पुलकश्चक्रे गर्गो निर्गत पुलकश्चक्रे तव सा ग्रजस्य नामानि तव साग्रजस्य नामानि यदुवंसाचार्यत्वात् सुनिभृतमिद मार्य कार्यमिति कथयन् का गर्गो निर्गतपुलकश्चक्रे तव साग्रजस्य नामानि कथमस्य नाम कुर्वे कथमस्य नाम कुर्वे सहस्रनाम्नो ह्यनन्तनाम्नो वा सहस्रनाम्नो ह्यनन्तनाम्नो वा इति नूनं गर्गमुनिश्चक्रे इति नूनं गर्गमुनिश्चक्रे तव नाम नाम रहसि विभो तव नाम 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 रहसि विभो कथमस्य नाम कुर्वे सहस्रनाम्नो ह्यनन्दनाम्नो वा इति नूनम् गर्गमुनिश्चक्रे तव नाम नाम, नाम रहसि विभो कृषिधातुणकाराभ्याम् कृषिधातु नकाराभ्याम् सत्तानन्दात्मताम् किलाभिलपत् सत्तानन्दात्मताम् किलाभिलपत् जगदघकर्षित्वम् वा जगदघकर्षित्वम् वा कथयदृशिः कृष्ण नाम ते व्यतनोत् कथयदृष्टिः कृष्ण नाम ते व्यतनोत् कृषि सत्तानन्दात्मताम् जगदघकर्षित्वम् वा कथय दृशिः कृष्ण नाम ते व्यतनोत् अन्यांश्च नाम भेदान् अन्यांश्च नाम भेदान् व्याकुर्वन्नग्रजे च रामादीन् व्याकुर्वन्नग्रजे च रामादीन् अतिमानुषानुभावम् अतिमानुषानुभावम् जगदत् म पित्रे जगदत् त्वाम पित्रे अन्यांश्च नामभेदान् व्या कुर्वन्नग्रजे च रामादीन् अतिमानुषानुभावम् न्यगद त्वाम पित्रे स्निह्यति यस्तव पुत्रे स्निह्यति यस्तव पुत्रे मुह्यति स न मायिकैः पुनः शोकैः मुह्यति सनमायिकैः पुनः शोकैः द्रुह्यति यस्य तु नस्ये द्रुह्यति यस्य तु न स्येत् द्रुह्यति यस्य तु ृह्यति यस्य तु नस्येदित्यवदत्ते नस्येदित्यवदत्ते महत्त्वमऋषिवर्यः महत्त्वमऋषिवर्यः स्निह्यति यस्तव पुत्रे मोह्यति स न मायिकैः पुनः शोकैः दृह्यति यः स तु न स्ये जेष्यति बहुतरदैत्यान् जेष्यति बहुतर दैत्यान् नेष्यति निज बन्धुलोकमलपदम् नेष्यति निज बन्धुलोकमलपदम् श्रोष्यति सुविमलकीर्तिरस्येति श्रोष्यति सुविमलकीर्तिरस्येति भवद्विभूतिमृषि रुचे जेष्यति बहुतरदैत्यान् नेष्यति निज लोकममलपदम् श्रोष्यति सुविमलकीर्तिरस्येति भवद्विभूतिमृषिरुचे अमुनैव सर्वदुर्गम् अमुनैव सर्वदुर्गम् तरितास्थ कृतास्थमत्र तिष्ठध्वम् कृतास्थमत्र तिष्ठध्वम् हरिरेवेत्यनभिलपन्नित्यादि हरिरेवेत्यनभिलवन्नित्यादि त्वामवर्णयत् स त्वामवर्णयत् स अमुनैव सर्वदुर्गम् तरितास्थरुतास्थमत्र ते श्लिष्ठध्वम् हरिदेवेत्यनभिलवन्नित्यादि वामवर्णयत् स गर्गेथ निर्गतेऽस्मिन् गर्गेथ निर्गतेऽस्मिन् नन्दित नन्द्यमानस्त्वम् नन्दित नन्दादि नन्द्यमानस्त्वम् मद्गदमुद्गत करुणो मद्गदमुद्गत करुणो निर्गमय श्रीमरुत्पुराधीश निर्गमय श्रीमरुत्पुराधीश గర్గే ధ నిర్గతేస్మిన్ నందిత నందాది నంద్యమానస్వం మగ్గరముద్గత కరుణో నిర్గమయ శ్రీ మరుత్పురాధీశ శ్రీకృష్ణునకు జాతకర్మారి సంస్కారములు అనే నలభై నాలుగవ దశకము సమాప్తము நாராயண நாராயண நாராயணவிாராயண நாராயணவி நாராயண நாராயணவி லக்ஷ்மி நாராயண நாராயண ஹரி ஓம்